इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। सर्वोच्च न्यायालयेन अद्य आदेशः प्रदत्तः यत् देशे पूजास्थलाधिनियमस्य अन्तर्गतं कानिचन नूतनानि प्रकरणानि पञ्जीकृतानि न भविष्यन्ति इति। छत्तीसगढ़े अद्य नारायणपुर मण्डले सुरक्षाबलैः सह जाते संघर्षे न्यूनातिन्यूनं 7 माओवादिनः मारिताः। पुर्तगालस्य विदेशमन्त्री पाउलो रंगेलः अद्य भारतस्य 4 दिवसीय आधिकारिक यात्रायाः कृते नवदिल्लीं प्रति आगतवान्। अपि च बैडमिण्टन् क्रीडायाम् अद्य चीनदेशस्य हांगझौ नगरे वर्ल्ड टूर इत्यस्य अन्तिमक्रीडायां त्रिषा जॉली गायत्री गोपीचन्दयोः भारतीय महिला युगल दलं समूहस्य तृतीये चरणे प्रविष्टम्। अथ वार्ताः विस्तरेण। सर्वोच्च न्यायालयेन अद्य आदेशः प्रदत्तः यत् देशे पूजास्थलाधिनियमस्य अन्तर्गतं कानिचन नूतनानि प्रकरणानि पञ्जीकृतानि न भविष्यन्ति। न्यायालयेन आदेशः दत्तः यत् दीर्घमान प्रकरणेषु उच्चन्यायालयस्य अग्रिम आदेशं यावत् अन्तिमः प्रभावी वा आदेशः न पारितः भविष्यति। मुख्य न्यायाधीशस्य संजीव खन्ना इत्यस्य नेतृत्वे विशेष पीठेन केन्द्र सर्वकारेण 1959 वर्षे कृतस्य अधिनियमस्य वैधतां समाह्वानयुतासु प्रदातृ याचिकासु उत्तरं 4 सप्ताहस्य आभ्यन्तरे एव दातुं कथितम्, यस्मिन् पूजास्थानं पुनः प्राप्तुं वा परिवर्तनं याचयितुं वा नवीन प्रकरणं पञ्जीकर्तुं निषिद्धमस्ति। अडानी समूहस्य विरुद्धं कथितस्य धनग्रहणस्य आरोपं तथा च कांग्रेस नेतॄणां अमेरिकादेशस्य जॉर्ज सोरोस फाउण्डेशन इत्यस्य च संयुतेः विषये सत्तापक्ष विपक्षयोः मध्ये कोलाहल कारणात् राज्यसभा आदिनं यावत् स्थगिता जाता। प्रथमस्य स्थगनस्य अनन्तरं यदा सदनस्य उपवेशनम् अपराह्ने 2 वादने आरब्धं तदा सदने पक्षविपक्षयोः सदस्यानां मध्ये पुनः मौखिकद्वन्द्वं समारब्धम्। अध्यक्षेण जगदीप धनखड़ेन कोलाहलस्य मध्ये कार्यजातं सञ्चालनस्य प्रयासोऽपि विहितः। संसदः HD देवगौड़ा अध्यक्षस्य विरुद्धम् अविश्वासप्रस्तावे विपक्षस्य आलोचनां कृतवान्। सः अवदत् यत् विपक्षेण सदनस्य कार्याचरणे सहयोगं करणीयम्। विपक्षनेता मल्लिकार्जुन खड़गे इत्येषः श्रीधनखड़स्य उपरि पक्षपातस्य आरोपं कृतवान्। सः आरोपितवान् यत् शासनारूढपक्षः कांग्रेसदलस्य विरुद्धं तथ्यहीनानि आरोपाणि करोति, अध्यक्षः च तान् प्रोत्साहयति। खड़गे इत्यस्य भाषणस्य समये उभयोः पक्षयोः सदस्याः स्वस्य विरोधं प्रदर्शनं निरन्तरं कृतवन्तः। अस्य कोलाहलस्य मध्ये अध्यक्षः सदनम् आदिनपर्यन्तं स्थगितवान्। छत्तीसगढ़े अद्य नारायणपुर मण्डले सुरक्षाबलैः सह जाते संघर्षे न्यूनातिन्यूनं 7 माओवादिनः मारिताः। केन्द्रीय आरक्षि बलस्य विशेष कार्यदलस्य मण्डलीय बलस्य च संयुक्त दलेन क्षेत्रे माओवादिनः उपस्थितेः विषये गुप्तसूचनाः सम्प्राप्य मण्डलस्य आबूझमाण क्षेत्रे अन्वेषण कार्यम् आरब्धम्। अन्वेषण अभियानावधौ भुशुण्डिकया प्रहारः जातः, यस्मिन् 7 माओवादिनः मारिताः। सुरक्षाबलेन हत माओवादीनां शवाः प्राप्ताः। अन्तिम सूचना प्राप्तिं यावत् क्षेत्रे दलयोः मध्ये द्वन्द्वं प्रचलति स्म। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। पुर्तगालस्य विदेशमन्त्री पाउलो रंगेलः अद्य भारतस्य 4 दिवसीय आधिकारिक यात्रायाः कृते नवदिल्लीं प्रति आगतवान्।
पुर्तगालस्य विदेशमन्त्रिणः भारतस्य प्रथमा आधिकारिक यात्रा अस्ति। स्वस्य भ्रमणकाले पुर्तगालस्य विदेशमन्त्री श्वः नवदिल्ल्यां विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण सह उपवेशनं करिष्यति। सः शनिवासरे कार्यक्रमेषु भागं ग्रहीतुं गोवानगरम् अपि गमिष्यति। दुर्घटना पीडितानां राशिरहित चिकित्सा योजना शीघ्रमेव सम्पूर्णे देशे आरप्स्यते। केन्द्रीय परिवहन राजमार्ग मन्त्री नितिन गडकरी अद्य प्रश्नकालसमये लोकसभायाम् उत्तरे एतत् उक्तम्। मन्त्री उक्तवान् यत् 6 राज्येषु प्रचलिता योजना उत्तरप्रदेशे अनन्तरं देशस्य शेषभागे च प्रारभ्यते। योजनायाः कारणात् मार्ग दुर्घटनायां पीडिताः चिकित्सालयेषु 1.5 लक्ष रूप्यकाणि यावत् राशिरहित चिकित्सां प्राप्तुं शक्नुवन्ति। इसमें जो व्हीकल इंश्योरेंस होगा उसमें 7 दिन तक का खर्चा या 1.5 लाख रुपए वो उनको तुरंत मिल जाएगा। मैं उनको और बताना चाहता हूं, उत्तर प्रदेश में ही इसकी शुरुआत हो रही है और अगले 3 महीने में ये पूरे देश में इस योजना की शुरुआत करेंगे। श्री गडकरी अवदत् यत् राशिरहित चिकित्सा योजना 6 राज्येषु 21% यावत् जनानां प्राणाः रक्षिताः। यत्र इदानीं योजना कार्यान्विता भवति। राजमार्गेषु वर्धमान दुर्घटनानां विषये चिन्तां प्रकटयन् मन्त्री सदस्यैः अनुरोधं कृतवान् यत् प्रत्येकस्मिन् मण्डले दुर्घटना निवारण समित्याः स्थापनां कुर्वन्तु, येन एतादृशानां मार्ग दुर्घटनानां कार्याणि द्रष्टुं शक्यते इति। केरल राज्ये भारतीय ऋतुविज्ञान विभागेन राज्यस्य 3 मण्डलानां कृते रक्तवार्णिकी सञ्चेतना प्रसारिता। अपि च प्रचण्ड वृष्टेः सम्भावनापि प्रकटिता अस्ति। अनेन विभागेन प्रसारित ऋतुवार्तानुसारि पथानामथिट्टा, एर्नाकुलम, इडुक्की मण्डलानां च कृते रक्तवार्णिकी सञ्चेतना प्रसारिता अस्ति। अन्येषां 5 मण्डलानां तिरुवनन्तपुरम, कोल्लम, अलपुझा, कोट्टायम, त्रिशूर इत्येतेषां च कृते नारङ्गवार्णिकी सञ्चेतनापि प्रसारिता अस्ति। अद्य नवदिल्ल्याम् इंडिया गेट इत्यत्र 22तमस्य दिव्य कला मेलकस्य आरम्भः जातः। सामाजिक न्याय सशक्तीकरण मन्त्रालयस्य अन्तर्गतं दिव्याङ्गजनानां सशक्तीकरण विभागः भारतस्य दिव्याङ्ग कलाकाराणां प्रतिभां, सृजनशीलतां, उद्यमशीलतां च प्रदर्शयितुं 11 दिवसीयस्य आयोजनस्य आयोजनं कुर्वन्नस्ति। शताधिकाः दिव्याङ्ग उद्यमिनः, शिल्पिनः च स्वस्य उत्पादानां, कौशलस्य च प्रदर्शनं करिष्यन्ति। अस्य मासस्य 22 दिनाङ्कपर्यन्तं प्रातः 11 वादनात् रात्रौ 9 वादनपर्यन्तं मेलकस्य आयोजनं भविष्यति। प्रसारभारती अद्य नवदिल्ल्यां हॉकी इंडिया इत्यनेन सह एकं सन्धिपत्रं हस्ताक्षरितवती। आगामिनः हॉकी इंडिया लीग इत्यस्य सजव प्रसारणं प्रदातुम् इयं सन्धि हस्ताक्षरिता, यया दूरदर्शनं 24,200 25,200 तमवर्षयोः हॉकी इंडिया लीग इत्यस्य आधिकारिक प्रसारकं भविष्यति। अस्मिन् अवसरे हॉकी इंडिया लीग HIL इत्यस्य शासकीय समित्याः सदस्यः भोलानाथ सिंह, प्रसारभारत्याः अध्यक्षः नवनीत सहगलः च ज्ञापनपत्रस्य आदानप्रदानं कृतवन्तौ। कार्यक्रमेऽस्मिन् प्रसारभारत्याः अन्येऽपि गणमान्याः उपस्थिताः आसन्। बैडमिण्टन क्रीडायाम् अद्य चीनदेशस्य हांगझौ नगरे वर्ल्ड टूर इत्यस्य अन्तिमक्रीडायां ट्रिशा जॉली, गायत्री गोपीचन्दयोः भारतीय महिला युगलदलं समूहस्य तृतीये चरणे प्रविष्टम्। अन्ते मुख्यवार्ताः पुनः एकवारम्। सर्वोच्च न्यायालयेन आदेशः दत्तः यत् देशे पूजास्थलाधिनियमस्य अन्तर्गतं कानिचन नूतनानि प्रकरणानि पञ्जीकृतानि न भविष्यन्ति। छत्तीसगढ़े अद्य नारायणपुरमण्डले सुरक्षाबलैः सह जाते संघर्षे न्यूनातिन्यूनं 7 माओवादिनः मारिताः। पुर्तगालस्य विदेशमन्त्री पाउलो रंगेलः अद्य भारतस्य 4 दिवसीय आधिकारिक यात्रायाः कृते नवदिल्लीं प्रति आगतवान्। इति वार्ताः।